संस्कृते कृत्रिमबुद्धिमत्तायाः प्रयोगः आधुनिकयुगे अतीव महत्त्वपूर्णः वर्तते। संस्कृतव्याकरणं पाणिनिमुनेः अष्टाध्यायीग्रन्थेन नियन्त्रितम् अस्ति, यद् वस्तुतः एकः एल्गोरिदम् इव कार्यं करोति। AI माध्यमेन एतेषां नियमानां प्रयोगः भाषायाः विश्लेषणे क्रियते। AI तन्त्रांशैः संस्कृतग्रन्थानां सरलभाषासु यथा हिन्दी आङ्ग्लभाषा वा अनुवादः सुलभः जातः अस्ति। गूगल अनुवाद सदृशाः मञ्चाः अधुना संस्कृतमपि समर्थयन्ति। भारते कोटिशः प्राचीनहस्तलेखाः सन्ति ये अद्यापि न पठिताः। ऑप्टिकल कैरेक्टर रिकग्निशन तन्त्रज्ञानेन AI एतान् हस्तलेखान् पठित्वा तेषां टङ्कनमयं पाठं निर्मातुं शक्नोति। AI प्रयोगेन संस्कृतं केवलं मन्दिराणां वा ग्रन्थानां भाषा न भूत्वा भविष्यस्य आधुनिकभाषारूपेण विकसिता भविष्यति।